ॐ श्रौत्रार्हन्ति च निर्गुणैर्महर्षिभिर्हृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे त्रयोविंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् त्रयोविंशे पाठे सर्वादौ तत्र वयम् इण्निष्ठायाम् इति सूत्रं पठितवन्तः। अस्य सूत्रस्य अर्थः दृष्टः। निरः कुशः निष्ठायाः इट् स्यात्। यस्य विभाषा इति निषेधे प्राप्ते पुनर्विधिः इत्युक्तम्। उदाहरणं तु निष्कुशितः इति दृष्टं। ततः अग्रे सूत्रं पठितं वसति क्षुधोरिट्। आभ्यां त्वानिष्ठयोः नित्यम् इट् स्यात् इति सूत्रस्य अर्थः दृष्टः। उषितः क्षुधितः इति उदाहरणद्वयं साधितं। तदनन्तरम् अञ्जेः पूजायाम् इति तत्र सूत्रान्तरम् अस्माभिः दृष्टं। पूजार्थात् अञ्चेः त्वानिष्ठयोः इट् स्यात् इति सूत्रस्य अर्थः दृष्टः। अञ्चितः इति रूपं साधितं। गतौ तु नाम गत्यर्थे तु अक्तः इति भवति इति तत्र पठितं। ततः लुभो विमोहने इति अग्रिमं सूत्रं पठितं। लुभः त्वानिष्ठयोः नित्यम् इट् स्यात् न तु गार्ध्ये इति सूत्रस्य अर्थः दृष्टः। लुभितः इति तत्र पदं उदाहरणम् अस्माभिः साधितं। गार्ध्ये अर्थे तु लुब्धः इति भवति इति च दृष्टं। ततः क्लिशः त्वानिष्ठयोः इति अग्रे सूत्रं पठितं। त्वानिष्ठयोः परतः क्लिशधातोः विकल्पेन इड् भवति इति सूत्रस्य अर्थः दृष्टः। क्लिश उपतापे अस्य नित्यं प्राप्ते क्लिशु विबाधने अस्य क्त्वायां विकल्पे सिद्धेऽपि निष्ठायां निषेधे प्राप्ते विकल्पः अयम् आरब्धः। क्लिशितः क्लिष्टः इति उदाहरणद्वयं विकल्पेन अत्र दृष्टं। ततः पूङश्च इति सूत्रं पठितं। पूङः त्वानिष्ठयोः इड्वा स्यात्। तत्र प्रथमाध्यायस्थं सूत्रं पठितं। पूङः त्वा च। पूङः त्वानिष्ठा च सेट् निष्ठा नाम सेट् क्त्वा सेट् च निष्ठा इड्वा स्यात् इति सूत्रस्य अर्थः दृष्टः। नैव पूङः क्त्वा निष्ठा च सेट् किन्न स्यात्। कितोदभावस्य निषेधः इति न उच्यते। तेन पवितः इति रूपं सिद्ध्यति। पक्षे पूतः इति च भवति। नाम इडभावपक्षे पूतः। अनिट्क्तः पूतः। सेट्क्तः पवितः। अनिट्क्ते पूतः इति रूपं। सेटिक्ते पवितः इति रूपम् इति विवेकः। तत्र उक्तं त्वाग्रहणम् उत्तरार्थं भवति नोपधात् इत्यत्र हि क्वैव सम्पद्यते इत्युक्तं। ततः निष्ठाशीं स्विदिमिति क्षुतिधृषः इति सूत्रम् अस्माभिः पठितम्। अस्य सूत्रार्थः अपि पठितः, परन्तु अस्य उदाहरणानि तु पठ्यमानानि सन्ति इतोपि। शीङादिभ्यः सेट् निष्ठा किन्न स्यात् इति अस्य सूत्रस्य अर्थः दृष्टः। शयितः इति एकम् उदाहरणं क्तप्रत्ययपरतः शयितवान् इति च उदाहरणान्तरं तत्र दृष्टम्। अनुबन्धनिर्देशः यङ्लुङ्निवृत्त्यर्थः नाम शीङ् इत्यत्र
स्थिपाशपा अनुबन्धेन निर्दिष्टं यद्गणेन च यत्रैकाजग्रहणं चैव पञ्चैतानि नयं लुकी। अतः प्रकृते अनुबन्धेन निर्देशः इति कृत्वा अयं तत्र कित्वप्रतिषेधः अयं लुकि न भवति। अतः तत्र शेष्यितः शेष्यितवान् इति इमानि रूपाणि एव भवन्ति। तदनन्तरम् आदिकर्मणि निष्ठा वक्तव्या इति वार्तिकम् अस्माभिः पठितम्। तत्र दीर्घकालव्यासक्तायाः कटाद्युत्पादनक्रियायाः आरम्भकालविशिष्टोंशः आदिकर्म भवति। क्रियाविशेषे एव, परन्तु आद्या क्रिया सा भवेत्। तत्र विद्यमानात् धातोः निष्ठा वक्तव्या इति सूत्रस्य अर्थः दृष्टः, वार्तिकस्य अर्थः दृष्टः। अपि च आद्येषु क्रियाक्षणेषु भूतेष्वपि क्रियायाः भूतत्वाभावात् भूते विहिता निष्ठा न प्राप्ता इति कृत्वा अयमारम्भः कृतः इति भावः। आदिकर्मणि क्तः कर्तरि च, तत्र मूलेपि एतत् सूत्रमग्रे पठितम्। एतेन उक्तम् आदिकर्मणि यः क्तः सः कर्तरि स्यात्। चाद्भावकर्मणोः नाम धातोः यथा योग्यत्वं कर्तरि भावे कर्मणि वा एते प्रयोगाः भवन्ति इति तत्र उक्तम्। ततः सूत्रमग्रे पठितं विभाषाभावादिकर्मणोः इदमपि पठ्यमानं वर्तते। भावे आदिकर्मणि च आदितः निष्ठायाः इड्वा स्यात्। आदित् यः धातुः तद्विषये इदम् उक्तं। प्रस्वेदितश्चैत्रः प्रस्वेदितं तेन प्रस्वेदितश्चैत्रः इति आदिकर्मणि तप्रत्यये परतः इदम् उदाहरणं। भावे तु प्रस्वेदितं तेन इदञ्च उदाहरणं दृष्टं। ततः अत्र कश्चन विचारः कृतः यत् निष्ठाशींस्विदित्यादिसूत्रे ञष्विदा इति भ्वादिः एव नाम भ्वादिगणस्थ एव धातुः अत्र गृह्यते। ईद्भिः साहचर्या नाम ईमिदा इत्यादीनां ईमिदा ईक्ष्विदा ईदृशा एते सर्वेपि सूत्रे अन्ये धातवः ईतः पठिताः इति कृत्वा ञष्विदा इत्यपि तत्र भ्वादिरेव गृह्यते, गणान्तरीयः न गृह्यते। निरनुबन्ध नाम अञीत् न गृह्यते, ईदेव गृह्यते इति भावः। अत्र इतोपि विचाराः कर्तव्याः वर्तन्ते। गतपाठे मूलम् आदाय एतावदेव अस्माभिः पठितं। गतपाठस्य अन्ते व्याख्यायाः इमाः पङ्क्तयः आसन्। आदिकर्मणि क्तः कर्तरि च चाद्भावकर्मणोरिति तयोरेव कृत्य इत्यतस्तदनुवृत्तेरिति भावः। प्रकृतः कटं देवदत्तः प्रकृतवान् कटं देवदत्तः इति भाष्ये उदाहृतम्। आरभ्यमाणकरणक्रियेति बोधः। विभाषा बहावादिकर्मणोः आदितो निष्ठाया इडवेति। आदितश्च इत्यत आदित इति स्वीदितः इत्यतनिष्ठाग्रहणं नेडवशि इत्यतो नेति चानुवर्तते इति भावः। निषेधस्य वैकल्पिकत्वात् पक्षे इडभ्यनुज्ञायते। प्रस्वेदितश्चैत्र इति चैत्रकर्तृका आरभ्यमाणप्रस्वेदनक्रियेत्यर्थः। ञीद्भिरिति ञिः इत येषान्ते ञीतः तैः मिदि प्रभृतिभिरिति तदर्थः। सः विषयः कित्वप्रतिषेधस्येति बोध्यम् इति एतावत्पर्यन्तः च व्याख्याभागः अस्माभिः गते पाठे पठितः। अयम् अस्मत्क्रमे त्रयोविंशः पाठः गतपाठः प्रवृत्तः अभूत्। अधुना तावत् अस्माकं क्रमे कृदन्तप्रकरणस्यास्य चतुर्विंशः पाठः आरब्धः भवति।
तत्र व्याख्यातारम् अग्रे पश्यामः। स्विद्यते स्त्विति तत्र उक्तं खलु, नाम निष्ठा शीं स्विदिमिति क्षुदिदृशः इत्यत्र ईष्विदा इत्येव इति भ्वादिगणस्थः ञीत् धातुरेव अत्र गृह्यते। श्विदा गात्र प्रक्षरणे इति दिवादिगणे ञीद् भिन्नः धातुः यः पठितः सः नात्र गृह्यते। सम्यक्। ततः अग्रे इदमुच्यमानमस्ति, स्विद्यतेस्तु स्विदित इत्येव। एवं खलु व्याख्याता तत्र कथयति, स्विद्यते स्त्विति ईष्विदा गात्रप्रक्षरणे इति दैवादिकस्य। अत्र कश्चन दोषः जातः अस्ति। अत्र श्विदा इत्येव वक्तव्यं। दैवादिकः धातुः कः? श्विदा। अर्थात् व्याख्याता अत्र भ्रमवशात् ञी इति पठितवान् अस्ति। सम्यक्। अतः प्रकृते श्विदा गात्रप्रक्षरणे इति दैवादिकस्य कित्वनिषेधविधौ ग्रहणं। पुनः किं कथयति? कित्वनिषेधः क्रियमाणः अस्ति खलु निष्ठाशीङ् इत्यनेन, तत्र उच्यमानमस्ति ईष्विदा इत्येव गृह्यते। अतः व्याख्यात्रा ईष्विदा गात्रप्रक्षरणे इति दैवादिकस्य इति वदन् अस्ति खलु, तत्र परिष्करणीयमस्ति। तत्र किं परिष्करणीयं नाम, दैवादिकस्य इति न वक्तव्यं, भौवादिकस्य इति वक्तव्यम् इति दोषः जातः अस्ति अत्र। सम्यक्। अतः पङ्क्तौ अत्र दैवादिकस्य इति यदुक्तं वर्तते तद् अपाकृत्य तत् स्थाने भौवादिकस्य इति ज्ञातव्यं, लेखनीयं वा तत्र। तद् लेखनप्रमाददोषाः अथवा प्रामादिकाः दोषाः। तत्र व्याख्यातुः विवेकः नास्ति इति नास्ति, कदाचित् सर्वेषां स्वाभावतया दोषाः जायन्ते। अस्तु, एवं तर्हि स्विद्यतेस्तु स्विदित इति कथयति। विभाषाभाव इति पक्षे इट् नाम विभाषाभावादिकर्मणोः विकल्पेन इट् खलु इति पक्षे इट्। अग्रे कथयति, कित्वनिषेधविधौ स्विद्यतेः ग्रहणभावात् कित्वान्न गुणः। एवं खलु, क्व स्विदितः इति, अन्यथा स्वेदितः इति अनिष्टं रूपं भवति स्म इति भावः। एवं खलु। अग्रे कथयति, अत्र स्विदादीनाम् आदितश्च इति इट् प्रतिषिध्यते। एवं खलु। पूर्वम् अस्माभिः सूत्रं पठितं खलु, आदितश्च किम्, आकारेतः निष्ठायाः इण न स्यात् इति। अतः स्विदादयः ये वर्तन्ते तत्र तु तदेव कथयति व्याख्याता, आदितश्च इति इट् प्रतिषेधनम्, इट् इत्येतस्य प्रतिषेधः भवति। भावादिकर्मणस्तु पक्षे इट् केन, श्वीदितो निष्ठायाम् इत्यनेन विकल्पेन इड् विधानं क्रियते। नाम एकस्मिन् पक्षे भवति अपरस्मिन् पक्षे न भवति इति भावः। एवं खलु। परन्तु आदिकर्मप्रसङ्गः स्यात् इत्यपि अस्ति। भावादिकर्मणोः पक्षे यदि इड् वक्तव्यः। समीचीनं। मूले कथयति ञिमिदा ञिक्ष्विदा दिवादी भ्वादी च। अस्मिन् विषये व्याख्याता किमपि न कथयन्नस्ति, अतः स्पष्टः एव विषयः इति कृत्वा। नाम ञिमिदा नाम सूत्रे स्विद् मिद् इति अस्ति खलु, मिदि अर्थात् ञिमिदा। तदनन्तरं क्षिदि इति अस्ति खलु, अर्थात् ञिक्ष्विदा दिवादी भ्वादी च। नाम ञिमिदा स्नेहनेति दैवादिकः धातुः, ञिक्ष्विदा इति भौवादिकः च धातुः वर्तते इति भावः। तर्हि ञिमिदा इत्येतस्य विकल्पेन रूपद्वयं कथयति, प्रमेदितः प्रमेदितवान् नैव। इटः पक्षे कथयन्नस्ति, क्तप्रत्यये पक्षे प्रमेदितः
क्तप्रत्ययाभावपक्षे प्रमेदितवान्, क्षन्तव्यक्तवतु प्रत्ययपक्षे प्रमेदितवान् इति कथयति। क्षिरि इत्येतस्य कथयति प्रक्षेदितः, प्रक्षेदितवान्। एवञ्च धृषधातुः, अत्र निधृषा इति धातुः भवति। तत्र कथयति ईदृशा प्रागल्भ्ये इति धातुः खलु पूर्वं पठितः, तद्विषये इदं कथयति। प्रदर्शितः, प्रदर्शितवान्, धर्षितन्तेन, सेट् किम् नाम धर्षितन्तेन एतावत्पर्यन्तं तु उदाहरणानि दृष्टानि। प्रकृतक्तप्रत्ययः आदिकर्मणि निष्ठावाच्या इत्यनेन, आदिकर्मणि क्तः कर्तरि च इत्यनेन तत्र यथा यथं कर्तरि भावे कर्मणि च क्तप्रत्ययः ज्ञेयः। क्तवतु प्रत्ययस्तु कर्तर्येव, सम्यक् एवं खलु। धर्षितन्तेन इत्यत्र भावे अस्ति, प्रदर्शितवान् इति कर्तरि अस्ति, प्रदर्शितः इति अपि कर्तरि, सम्यक्। इमानि तु उदाहरणानि भवन्ति। अग्रे उक्तं सेट् किम्, एतत् कस्य प्रत्युदाहरणम् उच्यमानमस्ति इति चेत् निष्ठाशीङ्स्विदिमिदिक्षुदिदृशः इत्यत्र उच्यमानमस्ति। एभ्यः सेण्निष्ठा किन्न स्यात्, सेट् निष्ठा इत्युच्यते। अपि च इटः तु विकल्पः अस्माभिः पठितः विभाषाभावादिकर्मणोः, अतः यस्मिन् पक्षे विभाषाभावादिकर्मणोः इत्यनेन सूत्रेण इडागमः न भवति तस्मिन् पक्षे तु तत्र प्रस्विन्नः, प्रस्विन्नन्तेन इत्यादि, नाम आदिना तत्र अन्यानि अपि उदाहरणानि तत्र द्रष्टव्यानि। यथा अग्रे धातुः वर्तते, आम् मिद् धातुः अस्ति खलु, तर्हि प्रमिन्नः, प्रमिन्नन्तेन, क्षिदधातुः क्षिण्णः, क्षिण्णन्तेन, धृषधातुः धृष्टः, धृष्टन्तेन, एवं रीत्या रूपाणि अत्र अवगन्तव्यानि। किमपि नास्ति, इडभावपक्षः आलोच्यमानः अथवा विचार्यमाणः वर्तते विभाषा भावादिकर्मणोः इत्यनेन यस्मिन् पक्षे इड न विधीयते सः पक्षः इत्यर्थः, सः पक्षः विचार्यमाणः अस्ति इत्यर्थः। अतः तत्र किन्न नाम कित्तुन्, कित्तु निषेधः, निषेधप्रवृत्तिः न भवति, कित्त्वं भवत्येव इति कृत्वा एव स्विन्नः प्रस्विन्न इत्यादिषु लघुपदगुणमपि न भवति इति भावः। समीचीनम् इति एतत् सूत्रगतः कश्चन विशेषः भवति। एवञ्च निष्ठाशीङ्स्विदिमिदिक्षुदिदृशः इत्यत्र पठिताः सर्वे धातवः अपि विचारिताः अभूवन्। इदानीम् इतः साक्षात् एतत् सूत्रसमनन्तरम् अष्टाध्याय्याम् अग्रिमं यत् सूत्रं वर्तते तदस्माभिः पठनीयं वर्तते। तत्र मूले व्याख्यायाञ्च अग्रे सूत्रं दृश्यते, मृषस्तितिक्षायाम् इति। तत्र मृषः इति पञ्चम्यन्तं पदं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। तितिक्षायाम् इति सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। तत्र सूत्रस्य अर्थकरणाय अत्र किं किम् अनुवर्तते इति द्रष्टव्यम्। इति चेत् निष्ठाशीङ्स्विदिमिदिक्षुदिदृशः इत्यतः निष्ठा, असंयोगाल् लिट् इत्यतः कित्, नक्त्वा सेट् इत्यतः न सेट् इति च अनुवर्तते। तत्सर्वं व्याख्याता अपि कथयन् अस्ति, कथयति तितिक्षा क्षमा। का नाम तितिक्षा इति चेत् क्षमा। सेणनिष्ठा किन्नेति मूले उक्तं खलु,
सेण्निष्ठा किं न स्यात् स्वात् इति जातमस्ति, तत्र यकारः कर्तव्यः, स्यात् इति अस्ति तत्। नाम अर्थः कः, नाम मृषधातोः विहिता या निष्ठा सा यदि सेट् तर्हि सा कित्वं न भजते, परन्तु तितिक्षार्थे गम्यमाने तितिक्षायाम् इति खलु उच्यमानमस्ति। अतः तदपि अवधेयम्। व्याख्याता कथयति शेषपूर्णमिदम्, अग्रे कथयति निष्ठा शिङ् इत्यतः निष्ठेति, नक्त्वा सेट् इत्यतः सेण्णेति, असंयोगात् लिट् इत्यतः किरिति चानुवर्तते इति भावः। अस्तु, तर्हि रूपं किं? मर्षितः, मर्षितवान् इति रूपद्वयं साधनीयं। वा न वा? मृष धातोः क्तप्रत्यये सति तस्य इडागमः भवति, इड्विकल्पः तर्हि केन? एतेनैव खलु। यत् अधुनैव अस्माभिः सूत्रं पूर्वं पठितं, विभाषाभावादिकर्मणोः, एवं खलु। आदिकर्मणः प्रसङ्गे एव इदमुच्यमानमस्ति, अतः तेनैव स्यात्। अतः मर्षितः इति इटः पक्षे, मर्षितवान् इति च इडभावपक्षे क्षन्तव्यः। मर्षितवान् इति तु इत्यत्रापि इड एव अस्ति, परन्तु प्रत्ययभेदः, तद् तु प्रत्ययः। अस्तु, अग्रे गच्छति। तितिक्षायां किम्? अपमृषितं वाक्यम्, अविस्पष्टमित्यर्थः, एवं खलु। अत्र नाम तितिक्षार्थः नास्ति, तितिक्षार्थः नास्ति इति कृत्वा सेट् निष्ठा कित्वनिषेधं न प्राप्नोति। सेट् निष्ठया कित्वनिषेधः प्राप्तः तितिक्षार्थे, अत एव धातोः पुगन्धलघुपदगुणः मर्षितः मर्षितवान् इत्यत्र सम्पन्नः खलु इति द्रष्टव्यं। नाम सूत्रस्य प्रकृते मुख्यतया यत् सूत्रं पठ्यमानमस्ति तस्य सूत्रस्य प्रयोजनं किं तद् द्रष्टव्यम्। तितिक्षार्थः यदि अस्ति तर्हि तु सेट् निष्ठा कित्वं प्राप्नोति एव। अतः तत्र कित्वकारणात् लघुपदगुणः न भवति, अतः अमृषितं वाक्यमित्येव भवति। अर्थः कः? अविस्पष्टमित्यर्थः इति भवति। सम्यक् इति एतावान् विशेषः एतत् सूत्रगतः भवति। इदानीम् अस्माभिः अग्रिमं सूत्रम् अत्र पठनीयम् अस्ति। तत्र व्याख्याता कथयति उदुपदहात् भावादिकर्मणोः, मूले पश्यामश्चेत् समग्रं सूत्रमेवं भवति। उदुपदहात् भावादिकर्मणोरन्यतरस्याम् इति। अत्र उदुपदहात् इति पञ्चमी विभक्तेः इदम् एकवचनान्तं पदं भवति। भावादिकर्मणोः सप्तमी विभक्तेः द्विवचनान्तमिदं भवति। अन्यतरस्याम् इति सप्तमी विभक्तिप्रतिरूपकम् अव्ययं भवति। निष्ठाशीं सुतिमदिक्षुतिदृशः इत्यतः निष्ठा इत्यनुवर्तते, असंयोगात् लिट् इत्यतः किद् इत्यनुवर्तते, नक्त्वा सेट् इत्यतः न सेट् इति च अनुवर्तते। समीचीनम्। सूत्रार्थः द्रष्टव्यः। व्याख्याता तु साक्षात् उदाहरणचर्चां कुर्वन् अस्ति, परन्तु मूले सूत्रार्थः स्पष्टतया उक्तः वर्तते। तत्र प्रथमं पदमस्ति खलु उदुपदहात्, तत्र विग्रहः ज्ञेयः। उत उपधा यस्य सः उदुपधः, तस्मात् उदुपदहात्, एवं खलु।
भावादिकर्मणोः भावश्च आदिकर्म च भावादिकर्मणि तयोः भावादिकर्मणोः यथा पूर्वमपि विभाषा भावादिकर्मणोः इत्यत्र यथा विग्रहः दृष्टः तद्वद अत्रापि विग्रहः अस्ति, नास्ति विशेषः। अस्तु, सूत्रार्थं पश्यन्तु। उदुपधात् परा भावादिकर्मणोः सेण्निष्ठा भावादिकर्मणो भावे आदिकर्मणि च विहिता वर्तते सेट्निष्ठा वा किन्न स्यात् नाम विकल्पेन किद्वद्भावं न प्राप्नोति। एवं खलु वस्तुतः विकल्पेन किद्वद्भावं न प्राप्नोति नाम कोऽर्थः नाम एकस्मिन् पक्षे किद्वद्भावस्य निषेधः भवति, अपरस्मिन् पक्षे किद्वद्भावस्य निषेधो न भवति इति खलु अर्थः। अतः तत्र निषेधः अथवा निषेधविकल्पः अथवा विधानविकल्पः उच्येत तर्हि उभयथापि विषयः समानः एव, परन्तु अनुवृत्तिकारणात् प्रकृते एतादृशः एव अर्थः कर्तव्यः भवति। समीचीनं। तत् उदाहरणे स्फुटीभविष्यति। मया पूर्वम् एकस्मिन् उदाहरणे आदिकर्मणितः कर्तरि च इत्यनेन क्वचिद् निष्ठाविधानमुक्तं। न न न तथा न। तेन तु कर्तरिभावे कर्मणि च आदिकर्मणि विहितस्य क्तस्य विधानम् उच्यते, नाम अर्थविशेषः उच्यते। आदिकर्मणितः कर्तरि च इति अर्थविधायकं सूत्रम् अस्ति। आदिकर्मणि क्तप्रत्ययस्तु आदिकर्मणि निष्ठा वाच्या इति वार्तिकेन एव इत्यपि अस्माभिः अग्रे सर्वदा पठनसमये अवधेयम् अवधातव्यम्। समीचीनम्। अस्तु, तत्र उदाहरणं पश्यामः। अपि च धातुः अत्र उदुपधः अपेक्षितः इत्यपि न कदापि विस्मर्तव्यम् अस्माभिः। सम्यक्। तत्र उदुपधम् उदाहरणं स्वीकरोति द्युत् इति। अतः मूले द्युतितं द्योतितम् इति रूपद्वयं दृश्यते, तदिदं साधनीयम्। समीचीनं। तत्र द्युत धातुः दीप्त्यर्थकः भवति, वयं जानीमः। अतः दीप्त्यर्थकात् द्युत् इति धातोः प्रकृते आदिकर्मणि क्तप्रत्ययः वक्तव्यः। आदिकर्मणि निष्ठा वाच्या। सम्यक्। ततः अत्र भावादिकर्मणोः आदिकर्मणि किमस्ति विभाषा भावादिकर्मणो इत्यनेन सूत्रेण विकल्पेन नैव तस्य प्रवृत्तिः अस्ति वा, क्षन्तव्यः, तस्य प्रवृत्तिः नास्ति। तस्य प्रवृत्तिः तु आदितः धातोः एव विषयः अस्ति खलु। एवमेव मर्षितः मर्षितवान् इत्यत्रापि तस्य प्रवृत्तिः नास्ति, तत्र मृषधातुः अस्ति। अस्तु, तस्य प्रवृत्तिः तु आदितः एव विषयः अस्ति। अस्तु, तर्हि द्युत् धातुः यः वर्तते अत्र तु इडागमः आर्धातुकसेड्बलादेः इत्यनेन एव वक्तव्यः। अस्तु, तर्हि एतेन किमुच्यते? उदुपधात् भावादिकर्मणोऽन्यतरस्यां प्रकृते द्युत् इति यः धातुः सः उदुपधः वर्तते, यतः तस्य उपधः उकारः अस्ति। सम्यक्। अतः तत्र प्रकृतसूत्रेण सेट् निष्ठा ईडागमः कृतः वर्तते। वा किन्न, तर्हि यस्मिन् पक्षे किन्न अर्थात् कित्वं निषिध्यते तस्मिन् प्रकृते लघुपदगुणः न भवति, द्युतितम् इत्येव भवति। यस्मिन् पक्षे किन्न इति नोच्यते अर्थात् कित्वनिषेधः नोच्यते, कित्वमेव तत्र नैव नैव न मया विपरीतम् उक्तं। किन्न इति यस्मिन् पक्षे उच्यते, सेट् निष्ठा किन्न इति यस्मिन् पक्षे उच्यते तस्मिन् पक्षे तु लघुपदगुणः भवति खलु, तदा द्योतितं मूले यद्वितीयं रूपम् उक्तमस्ति। सम्यक्। यस्मिन् पक्षे तु कित्वं भवत्येव,
सेटनिष्ठा कित् भवत्येव तस्मिन् पक्षे तु नीतिज इत्यस्य प्रवृत्त्या लघुपदगुणः न भवति द्युतितम् इति भवति इति भावः। एवं खलु इति एकम् उदाहरणम्। अपि च आदिकर्मणो किमुक्तम् उदुपधात् भावादिकर्मणोरन्यतरस्यां भावादिकर्मणोः विहिता या सेटनिष्ठा, तर्हि सेटनिष्ठा प्रकृते आदिकर्मणिक्तः आदिकर्मणिनिष्ठा वाच्य आदिकर्मणिक्तः कर्तरि च इति उभयोः साहाय्येन प्रवर्तते इति भावः। व्याख्याता कथयति भावे उदाहरति मुदितम् इत्यादि मूले पश्यन्तु। मुदितं मोदितं साधुना। तर्हि मुदितम् अत्र लघुपदगुणः न दृश्यते अतः अर्थात् उदुपधात् भावादिकर्मणोरन्यतरस्याम् इत्यनेन प्रकृते अकित्वपक्षः अयं, क्षन्तव्य कित्वपक्षः अयं। यतः क्तस्य कित् कारणात् प्रकृते पुगन्तलघुपदस्य च इति न प्रवर्तते इति भावः। सम्यक्। ततः मोदितं साधुना अत्र तु कित्वनिषेधः क्तस्य, कित्वनिषेधः अकित् सम्पन्नः क्तः चेत् तर्हि लघुपदगुणः भवति। मोदितं साधुना भावे इदम् अस्ति। तर्हि इतः पूर्वं यद् उदाहृतं किं द्युतितं द्योतितं तदपि भावे एव इति चिन्तयामि अहं, यतोहि व्याख्याता अग्रे कथयति आदिकर्मण्युदाहरति इति। एवं खलु। परन्तु अस्तु, भावे एतावता उदाहृतम्, इदानीम् आदिकर्मणि उदाह्रियमाणं वर्तते। तर्हि भावे अपि क्तप्रत्ययश्चेत् आदिकर्मणि निष्ठा वाचा आदिकर्मणि कर्तरिक्ता च तेनैव खलु तद् वार्तिकसूत्राभ्यामेव खलु अथवा सूत्रवार्तिकाभ्यामेव खलु। यतः आदिकर्मणि क्तप्रत्ययः वार्तिकेन अर्थविशेषे विधानं तु सूत्रेण वा न वा? आम्। आदिकर्मण्युदाहरति प्रद्युतितः प्रद्योतितः साधुः। आम्। तर्हि तत्र इदमपि अवगन्तव्यं, भावेति विशेषेण गत उदाहरणद्वयाय उक्तं खलु, तत्र आदिकर्मविषयः नास्ति। यतः भावे क्तप्रत्ययस्तु पूर्वमेव खलु अस्माभिः पठितः। पूर्वं नाम भूते एतेन विहितः क्तप्रत्ययः भावे अपि च कर्मणोः भवति खलु। आदिकर्मणि विहितः क्तप्रत्ययः भावे कर्मणि कर्तरि च सर्वत्र भवति इति विशेषः, इति भेदः अत्र बुद्धौ स्थापनीयः। सम्यक्। ईषदेव भेदः अस्ति, आदिकर्मार्थभेदः वर्तते तावदेव। आदिकर्मत्वं यत्र नास्ति तत्र तु क्तप्रत्ययः भावकर्मणोरेव इत्यपि समर्थव्यं। समीचीनम्। अतः एते विषयाः सूक्ष्मतया बुद्धौ स्थापनीयाः। अस्तु, आदिकर्मण्युदाहरति प्रद्युतः प्रद्योतितः साधुरिति कथयति। आदिकर्मणि कर्तरिक्तः, तर्हि एतेन गत उदाहरणद्वये नाम द्युतितं द्योतितं मुदितं मोदितं साधुना इति उदाहरणद्वये भावे एव क्तप्रत्ययः अस्ति, आदिकर्मणि भावे क्तप्रत्ययः नास्ति। सम्यक्। तर्हि अत्र प्रमुदितः प्रद्योतितः साधुः इत्यत्र तु आदिकर्मणि कर्तरिक्तप्रत्ययः अस्ति इत्यपि समर्थव्यम्। साधुः अत्र बोध्यमानः वर्तते। तर्हि प्रकृते सेटः निष्ठायाः विकल्पेन कित्वद्वारा प्रद्युतितः प्रद्योतितः इति रूपद्वयं लब्धं भवति इति भावः। मुदधातोः नाम अन्यम् उदुपधं धातुं स्वीकृत्य अपि उदाहरति मूले प्रमुदितः प्रमोदितः साधुः। एतेन एषापि स्पष्टता अस्माकं जाता, नाम भावे क्तप्रत्ययः तु निष्ठा इत्यनेनैव भूते यः भवति। आदिकर्मणि क्तप्रत्ययः तु भावे कर्तरि कर्मणि सर्वत्र भवति इति भावः। सर्वत्र नाम त्रिषु अपि स्थलेषु भवति इति भावः। एवं खलु। इदानीम् अत्र प्रत्युदाहरणं प्रस्तूयते। व्याख्याता कथयति उदुपधात् किं विदितम् इति मूले अस्ति खलु। उदुपधात् किं विदितं
विदज्ञाने इति वेत्तेः रूपं वेत्ते रूपम् इत्यत्र तु तत्र रोडि इत्यादिकं जातं वर्तते इति भावः। एवं खलु। ततः नाम अस्य उदुपधत्वं नास्ति, इदुपधत्वम् अस्ति इति कृत्वा प्रकृते उदुपदहात् भावादिकर्मणोऽनन्तरस्याम् इत्यनेन यद् विहितं विकल्पेन यत् कार्यं कृतं तदत्र न भवति। अत्र तु तत्र विदितं क्तप्रत्ययः सेट् किदेव भवति, अतः लघुपदगुणः न भवति इति भावः। अग्रे कथयति भाव इत्यादि किम् मूले अस्ति खलु, भाव इत्यादि नाम भावादिकर्मणोः इति कुतः उच्यते? कथयति रुचितं कार्षापणम् इति कथयति। नाम रुचितम् इत्यत्र रुचधातोः या निष्ठा वर्तते, सेट् निष्ठा वर्तते, रुचधातुः यद्यपि तत्र उदुपधः एव वर्तते, परन्तु सेट् निष्ठा क्तप्रत्ययः यः वर्तते सः भावे आदिकर्मणि अर्थे वा तत्र न विहितः वर्तते इति भावः। एवं खलु। ततः सेट् किं कृष्टं, कृषधातुः वर्तते, अस्मात् अयम् उदुपदः वर्तते, अस्मात् क्तप्रत्ययः परतः विहितः। सर्वाः योग्यताः अत्र सन्ति, भावे वा आदिकर्मणि वा अत्र क्तप्रत्ययः अपि वक्तुं शक्यते, परन्तु अयं धातुरेव अनिट्, अत्र सेड् नाम इडागमः एव न भवति, अतः विकल्पेन अस्य अकित्वकरणस्य प्रयोजनमपि नास्ति। अतः सामान्येन क्तस्य कित्वात् प्रकृते लघुपदगुणः न भवति इत्येव इति विशेषः। ततः अग्रे उच्यते आम् वार्तिकमस्ति अग्रे, शब्विकरणेभ्य एव इष्यते। नाम उदुपधाः धातवः अपि शब्विकरणाः नाम विकरणान्तरीयाः न भवेयुः, शप् विकरणं नाम भौवादिकाः एव भवेयुः इति। एवं खलु। कथयति न भौवादिकाः इति न, शब्विकरणं यत्र यत्र भवति, शब्विकरणस्य यत्र यत्र श्रवणं भवति तत्र तत्र प्रायः भुवादिगणः एव विवक्षितः स्यात्। यतः अदादिगणः यद्यपि तत्र शब् आयाति परन्तु न तिष्ठति, अत एव तस्य लुग्विकरणः इति उच्यते। लुग्विकरणः श्लुविकरणः एवं रीत्या वदामः खलु। कथयति गुध्यतेर्गुधितमिति, मूले पश्यन्तु, गुध्यतेर्गुधितम्, अत्र सेट् क्ताः किदेव उदुपदः अस्ति चेदपि विकल्पेन अकित्वं न भवति। व्याख्याता कथयति गुधपरिवेष्टने दिवादिः सेट्कः दैवादिकः अस्ति एषः, शन्विकरणः न तु शब्विकरणः, अथवा वार्तिकेन इदं नियम्यते, विकरणेभ्य एव इष्यते इति। समीचीनम् इति एतावान् विशेषः उदुपदहात् भावादिकर्मणोरन्यतरस्याम् इत्येतत् सूत्रगतः भवति। अतः तत् आदिकर्म प्रपञ्चनम् आदिकर्मविषयः अत्र सुष्ठुतया अस्माभिः द्रष्टव्यः, चिन्तनीयः, तेन आदिकर्मसम्बद्धा एषा सर्वापि चर्चा स्पष्टा भवति इति भावः। अस्तु, इदानीम् अग्रिमं सूत्रं पश्यामः। षष्ठं सूत्रं निष्ठासम्बद्धम् अग्रे उच्यमानमस्ति। मूले व्याख्यायां च सूत्रं दृश्यते, निष्ठायां सेटि इति खलु। तत्र
निष्ठायां सेटि इति सूत्रे निष्ठायाम् इति प्रथमं पदं सप्तम्यन्तं, सेटि इति सप्तम्यन्तम्। इटा सह सेट् तस्मिन् सेटि। व्याख्याता कथयति णेर्लोपः स्यादिति। तत्र कथमयम् अर्थः लब्धः इति चेत् कथयति शेषपूर्णमिदं णेर्णिटि इत्यतः णेः इति आतो लोपः इत्यस्मात् लोप इति चानुवर्तते, इत्यस्मात् एवम् इत्यस्मात् लोप इति चानुवर्तते इति भावः। अनिटीति निषेधात् अप्राप्ते आरम्भः। एवं खलु सूत्रार्थः मूले उक्तः खलु णेर्लोपः स्यात् नाम निष्ठायां परतः। तत्रापि कीदृश्यां निष्ठायां परतः सेटि, इटा सहितः सेट् तस्मिन् सेटि, इटा सह सेट् तस्मिन् सेटि, सः स्थाने सा सभावः भवति। सम्यक्। अतः तत्र उच्यते णेर्लोपः स्यात्। तर्हि उदाहरणं द्रष्टव्यं। स्पष्टमस्ति यत् प्रकृते ण्यन्तः धातुः कश्चन अपेक्षितः इति। भावितः भावितवान् भूधातोः णिच् हेतुमण्णिच्। तत्र णिचि सति धातोः अचुन्यणित् इत्यनेन वृद्धिः आवादेशः भाव इभावि क्तप्रत्ययः। क्तप्रत्ययः कस्मिन् अपि अर्थे अत्र द्रष्टुं शक्यः। भूतार्थे भावकर्मणोः कर्मणि तु न भविष्यति, भावे भविष्यति। आदिकर्मणि क्तः कर्तरि चेत् कर्तरि अपि भवेत्। अस्तु, तर्हि भावितः भावितवान् प्रकृते तदेव इदानीं णेर्लोपः स्यात्। प्रकृते भाविता अस्याम् अवस्थायां क्तप्रत्ययस्य आर्धधातुकसेडबलादेः इत्यनेन इडागमः भवति। भावि इता अस्याम् अवस्थायां निष्ठायां सेटि इत्यनेन णेः लोपः भवति। अन्यथा गुणः स्यात् अयादेशे च सति भावयितः इति अनिष्टं रूपं स्यात्। एवमेव क्तवत् प्रत्ययपक्षे अपि भावयितवान् इति स्यात्, परन्तु तन्न भवति, भावितवान् इत्येव भवति इति अत्र विशेषः द्रष्टव्यः। समीचीनम्। अग्रे कथयति टुओष्वि गतिवृद्ध्योः अस्मात् क्ते आह, नाम क्तप्रत्ययपरतः आह, श्वीदित इति नेडिति। श्वीदितो निष्ठायाम् इत्यत्र अस्माभिः ईदितः एव चर्चा कृता खलु पूर्वं। श्वीधातोः अधुना क्रियमाणा अस्ति। टुओष्वि गतिवृद्ध्योः श्वी इति धातुः नेट् नाम इट् न भवति। सम्प्रसारणम् इति अग्रे उक्तं खलु। सम्प्रसारणं नाम श्वी क्ता केन यजादित्वादिभावः नाम वचसुभिः यजादिनाङ् इत्यनेन सूत्रेण प्रकृते सम्प्रसारणं भवति इति भावः। कथयति सम्प्रसारणे पूर्वरूपे हलः इति दीर्घे ओदितश्च इति निष्ठान्नत्वे रूपमाह शूनः इति। नाम निष्ठायां सेटि इत्यनेन सम्बन्धः नास्ति। पूर्वं श्वीतो निष्ठायाम् इति पठितस्य सूत्रस्य इति पठिते सूत्रे श्वीधातोः सम्बद्धम् इदम् उदाहरणम् उच्यमानं वर्तते। एवं खलु। शून इति कथयति यद्यपि मूले ओदितश्च इत्यत्र उच्छून् इत्युदाहृतमेव, तथापि विशेषविवक्षया पुनः इह उपन्यासः इति। का सा विशेषविवक्षा इति तु पश्यामः। कथयति अत्र अल्विधित्वेपि हलः इति आरम्भसामर्थ्यादेव पूर्वरूपस्य सम्प्रसारणम्। नाम अल्विधिः अस्ति अत्र,
नाम तत्र श्वीधातुः भवति खलु तत्प्रत्ययः वचुवेयादिनाङ्किति इत्यनेन सम्प्रसारणं वकारस्य स्थाने उ इति एवं खलु। अतः उ इ त पूर्वरूपं भवति शु त। ततश्च हलः इत्यनेन दीर्घे शूत ओदितश्च इत्यनेन त्वे शून। तर्हि कथयति अल् विधित्वेपि हलः इति आरम्भसामर्थ्यादेव हलः इत्यनेन अस्माभिः दीर्घः खलु कृतः। हलः इति आरम्भसामर्थ्यं पूर्वरूपस्य सम्प्रसारणं भवति। किमर्थमिदमुच्यमानमस्ति पश्यामः अग्रे पठामः। न च नित्यत्वात् सम्प्रसारणपूर्वरूपयोः शुकः किति इत्येव निषेधसिद्धेः श्विग्रहणं व्यर्थमिति वाच्यम्। अत्र अस्ति विशेषः खलु। न च नित्यत्वात् सम्प्रसारणपूर्वरूपयोः सम्प्रसारणं कृतं पूर्वरूपं कृतं तदा चेत् उगन्तत्वमस्य आयाति एव खलु शू त। अतः शुकः किति निषेधसिद्धेः नाम शुकः किति इत्यनेनैव इटः निषेधः सिद्धः भवति। श्वीग्रहणं व्यर्थं क्व श्वीदितो निष्ठायाम् इत्यत्र श्वीग्रहणं व्यर्थमिति वाच्यं। तथा न वक्तव्यं कुतः तत् कथयति अग्रे। शुकः किति इत्यत्र एकाचोपदेशेऽनुदात्तात् इति उपदेशे इत्यनुवृत्तेः। तथा च उपदेशे उगन्तत्वाभावात् उपदेशे तु उगन्तत्वं नास्ति खलु धातोः श्वी इत्येतस्य उपदेशे तु इगन्तत्वमेव खलु अस्ति। तदेव कथयति उगन्तत्वाभावात् निषेधः प्राप्तौ श्वीग्रहणं क्व श्वीदितो निष्ठायाम् इत्यत्र कथयति। अदेव स्तीर्त्वा इत्यादौ उपदेशे उगन्तत्वमादाय इणनिषेधसिद्धिः इत्यलम्। स्तृ धातोः विषये इदमुच्यमानमस्ति वा इति भाति। स्तीर्त्वा इत्यादौ उपदेशे उगन्तत्वम् आदाय नाम उपदेशे उगन्तत्वम् अस्ति तस्य स्तृ इति ऋवर्णः उक् प्रत्याहारयन्त्र भवति खलु। इणनिषेधसिद्धिः इत्यलं नाम इणनिषेधसिद्धिः जायते केन शुकः किति इत्यनेन। परन्तु प्रथम नाम अस्तु अयं विचारस्तु स्पष्टः न च इत्यतः आरभ्य परन्तु ततः पूर्वं पङ्क्तिः उक्ता खलु किम् अत्र अल्विधित्वेपि हलः इति आरम्भसामर्थ्यादेव पूर्वरूपस्य सम्प्रसारणम्। तत्र हलः इत्यस्य सूत्रार्थं पश्यामश्चेत् अङ्गावयवात् हलः परं यत् सम्प्रसारणं तदङ्गस्य दीर्घः स्यात् इति खलु तस्य अर्थः भवति। नाम अङ्गावयवात् हलः परं यत् सम्प्रसारणम् अत्र अङ्गावयवात् परं अङ्गावयवः हल्कः तस्मात् परं सम्प्रसारणं किम् अत्र उपस्थाने उ इति सम्प्रसारणं जातमस्ति। तदङ्गस्य दीर्घः भवति नाम तदङ्गस्य दीर्घो भवति एवं खलु। तर्हि तदङ्गस्य दीर्घः यदि स्यात् शू इति लभ्यते खलु। व्याख्याता किं कथयन्नस्ति अत्र अल्विधित्वेपि अल्विधिः अस्ति नाम अस्य एकस्य वस्थाने उ इति सम्प्रसारणं कृतमस्ति। हलः इति आरम्भसामर्थ्यादेव पूर्वरूपस्य सम्प्रसारणत्वं नाम पूर्वरूपं यदत्र कृतं वर्तते तस्य सम्प्रसारणत्वं भवति। दीर्घाय सम्प्रसारणत्वम् अपेक्षितं नाम पूर्वरूपविधानानन्तरं तस्य सम्प्रसारणत्वं न स्यात् खलु इति आशङ्कायां तत्र हलः इति आरम्भसामर्थ्यादेव पूर्वरूपस्य अपि सम्प्रसारणत्वम् अत्र वक्तव्यं भवति येन हलः इत्येतस्य प्रवृत्तिः स्यात् अन्यथा हलः इति सूत्रं व्यर्थं स्यात् इति एषा विवक्षा अत्र व्याख्यातुः स्यात् इति अहं चिन्तयामि। विशेषं तु भवन्तस्तत्र सुधियः श्रोतारः प्रकृते परिष्कृत्य गृहीष्यन्ति एव। अस्तु ततः
अग्रे कथयति व्याख्याता ईदित उदाहरति दीप्त इति परन्तु ततः पूर्वम् आमां तदेव अस्ति मूले दीप्तः श्वीदितो निष्ठायाम् इत्यत्र श्वी इत्येतस्मिन् विषये चर्चा कृता ईदितः विषये चर्चा क्रियमाणा वर्तते दीप्त इति कथयति दीप्ति दिवि दीप्तौ इति धातुः अत्र भवति दैवादिकः अतः कथयति दिवादिः ईदित्वान् नेट् ईदित् अस्ति अयं धातुः इति कृत्वा श्वीदितो निष्ठायाम् इत्यनेन ईडागमः अत्र न भवति अतः दीप्त दीप्तः अर्थात् क्तप्रत्ययः इति भावः गूढ इति कथयति ऊदित्वेन वेट्कत्वात् यस्य विभाषा इति नेट् क्व गूढः गुः संवर्णे इति धातुः भवति तस्य प्रत्ययपरतः गूढः इति भवति ढत्व धत्व ष्टुत्व ढलोपदीर्घाः ढत्वं नाम होडः धत्वं नाम झषस्तथोर्धोधः ष्टुत्वं नाम ष्टुनाष्टुः ढलोपः नाम ढोढेलोपः दीर्घः नाम ढलोपे पूर्वस्य दीर्घोणः इति भावः एषा प्रक्रिया नूतना नास्ति अस्माकं कृते असकृतपूर्वं चर्चितैव अस्ति वनुवतः इति कथयति तनुततः मूले अस्ति खलु व्याख्याता कथयति उदितो वा इति क्त्वायां वेट्कत्वात् यस्य विभाषा इति नेट् किमपि नास्ति यस्य विभाषा इत्येतस्यैव प्रपञ्चनं क्रियमाणमस्ति इदम् अग्रे कथयति अनुदात्तोपदेशवनतितनोत्यादीनां मनुनासिकलोपो झलिङ् इति नकारलोपः क्व वनु तनु नाम वन्तन् उकारस्य लोपानन्तरं वन्तन् अनयोः नकारस्य लोपः एतेन भवति इति भावः सम्यक् मूले तनु ततः एतदनन्तरं पूर्णविरामः स्थापनीयः ततः परम् अग्रिमः विचारः व्याख्याता कथयति पतेः सनि इति मूले पश्यन्तु पतेः सनि तत्र मूले पङ्क्तिः पठनीया पतेः सनि वेट्कत्वात् इडभावे प्राप्ते द्वितीयाश्दातीतपतितगतात्यस्थप्राप्तापन्नैः इति सूत्रे निपातनात् इट् एवं खलु कथयति पत्लुगतौ अस्य तनिपतिदरिद्राणामुपसङ्ख्यानम् इति सनि वेट्कत्वात् नाम सनि परतः वेट्कत्वं भवति यस्य विभाषा इति निष्ठायाम् इणनिषेधे प्राप्ते इत्यर्थः निष्ठायाम् इणनिषेधः प्राप्तः भवति यस्य विभाषा इत्यनेन परन्तु तथापि अत्र इट् भवति एव कुतः तदेव कथयति पतितशब्दे इटं साधयितुं युक्त्यन्तरमाह सेसिचिति अस्तु अस्तु इदं तु युक्त्यन्तरं परन्तु एका युक्तिः तु उक्ता एव नाम द्वितीयाश्रितातीतपतित तत्र स्वयं सूत्रकारेण एव पतित इति प्रयोगः कृतः वर्तते अतः तत्र तस्मिन् सूत्रे पतित इति इटः निपातनं वक्तव्यं यस्य विभाषा इत्येतस्य प्रवृत्तिः न भवति इति वक्तव्यम् युक्त्यन्तरमाह किं सेसिचि मूले उक्तं खलु सेसिचि इति वेट्कत्वात् सिद्धे कृन्तत्यादीनाम् ईदित्वेन अनित्यत्वज्ञापनात् वा इति अस्ति पङ्क्तिः अस्याः पङ्क्तेः अर्थज्ञानाय सर्वादौ तु तावत् पूर्वं पठितस्य सेसिचि कृतच्छृतच्छृतच्छृतनृतः इत्येतस्य सूत्रस्य अर्थः ज्ञातव्यः किमुक्तं एभ्यः नाम कृतादयः ये तत्र धातवः पठिताः वर्तन्ते एभ्यः परस्य सिज्भिन्नस्य सादेः आर्धधातुकस्य इड्वा स्यात् प्रतिष्यति नर्त्स्यति इत्यादीनि उदाहरणानि तत्र पठितानि खलु इदानीम् अत्र पश्यन्तु किं कथयति व्याख्याता कथयन्नस्ति तत्र मूले एकवारं पङ्क्तिं पुनः पठित्वा आगच्छामः सेसिचि इति वेट्कत्वात् सिद्धे खलु तत्र एभ्यः परस्य सिज्भिन्नस्य सादेः आर्धधातुकस्य इड्वा स्यात् एभ्यः परेभ्यः नाम एभ्यः तत्र कृतच्छृत छृद् नृत्
तृद् नृत् एते धातवः पठिताः वर्तन्ते। काशिकायां तत्र उक्तं सकारादौ असिचि आर्धधातुके कृतचिरुतचिरुतनृते एतेभ्यः धातुभ्यः वाय्डागमः भवति। अस्तु कथयति सेसिचि इति मूले सेसिचि इति वेट्कत्वात् सिद्धे कृन्तत्यादीनाम् ईदित्वे अनित्यत्वज्ञापनात्वा तत्र अनित्यत्वमत्र उच्यमानमस्ति, तद् द्रष्टव्यम्। अत्र सिद्धान्तः सम्यक्तया ज्ञेयः। अस्तु, इदानीं व्याख्यां प्रति आगच्छामः। तत्र उच्यते कृतिच्छेदने धृतिहिंसाशन्थनयोः नृतिगात्रविक्षेपे येषाम् ईदित्वं श्वीदितोनिष्ठायाम् इति इणनिषेधार्थम् इति वक्तव्यम्। तत्तु न सम्भवति। कुतः न सम्भवति? येषां सेसिचि कृतचिरुतचिरुतनृतः इति सकारादौ वेट्कतया यस्य विभाषा इति इत्येव निष्ठायां नित्यम् इणनिषेधसिद्धेः। अतः श्वीदितोनिष्ठायाम् इत्यनेन तत्र इणनिषेधः वक्तव्यः इति नास्ति। यस्य विभाषा इत्यनेनैव निषेधः सिद्धः भवति इति भावः। कथयति ततश्च येषाम् ईदितकरणात् यस्य विभाषा इति इणनिषेधस्य अनिश्चित्वं विज्ञायते। पश्यन्तु, युक्तिः अस्ति अत्र। यस्य विभाषा इति अनित्यत्वं विज्ञायते। यतः तत्र ईदित्करणं किमर्थं कृतं? यस्य विभाषा इत्यनेनैव सिद्धं भवति खलु। ईदित्करणं व्यर्थं खलु। श्वीदितोनिष्ठायाम् इत्येतदर्थम् ईदित्करणं कर्तव्यमिति न युज्यते खलु। कथयति एवञ्च अग्रे कथयति एवञ्च कृतादीनां यस्य विभाषा इति इणनिषेधस्य अभावसम्भावनायां श्वीदितः निष्ठायाम् इति इणनिषेधार्थम् ईदित्वम् अर्थवत्। नाम सेसिचित्यत्र कृतादयः ये पठिताः वर्तन्ते तेषां यस्य विभाषा इति इणनिषेधस्य अभावसम्भावनायां, यतो हि अनित्यत्वम् इति ज्ञापितं खलु, श्वीदितः निष्ठायाम् इति इणनिषेधार्थम् ईदित्करणम् अर्थवत् भवति। तस्य प्रयोजनं साध्यते। तथा च पतितशब्दे यस्य विभाषा इति अनित्यत्वान्न भवति इत्यर्थः। इति अपरः एषः उपायः अत्र उक्तः। तत्र मूले उक्तं खलु कृन्तत्यादि नाम कृतिच्छेदनित्यादयः धातवः ये पठिताः वर्तन्ते सेसिचि इत्यादि सूत्रे। कृतिच्छेदने इति तौदादिकः धातुः क्षेमचादिनाम् इत्यनेन मुमागमः तत्र भवति। कृन्तति मकारस्य अनुस्वारः परसरणत्वात् कृन्तति कृन्ततः कृन्तन्ति इत्यादीनि रूपाणि साधितानि खलु। तद्विषये कथयन् अस्ति उपरि श्रीपान् निर्दिश्य किं कृन्तत्यादीनां, कृन्ततिः आदिः येषां ते कृन्तत्यादीनां ते क्व सेसिचि इति सूत्रे ये वर्तन्ते तेषां विषयमुच्यमानमस्ति। कृन्तत्यादीनाम् ईदित्वेन अनित्यत्वज्ञापनाद्वा, तदेव व्याख्याता कथयन् अस्ति तेनेति यस्य विभाषा इत्यस्य अनित्यत्वज्ञापनेन इत्यर्थः। तेन धावितम् अभिराजधिया धावितम् इभराजधिया। तत्र धावितमिति एकः प्रयोगः इभराजधिया। इभराजः नाम गजराज। इभ इति गजस्यापि नामान्तरं भवति खलु, संज्ञान्तरं। कथयति धावितं धावु इति धातुः अस्ति खलु। तत्र कथयति स्वरति सूति सूयति धूयोदितो वा इति धूयः वेट्कत्वेऽपि यस्य विभाषा इति इणनिषेधो नेति भावः। एवं खलु। कुतः? यस्य विभाषा इत्येतस्य अनित्यत्वात् इति भावः। अतः धावितम् इति प्रयोगः अपि सिद्ध्यति। अत्र इडागमः भवत्येव इति भावः। अग्रे अपि अत्र एकः रुचिकरः विचारः अस्ति। पश्यन्तु, व्याख्याता कथयति ननु दरिद्राधातोः तनिपतिदरिद्राणाम् उपसङ्ख्यानम् इति सनिवेट्कत्वात् यस्य विभाषा इति निष्ठायां निषेधः स्यादित्यत आह यस्य विभाषेत्यत्रेति। मूले पश्यन्तु, यस्य विभाषा इत्यत्र एकाचः इत्येव तत्र एकाच उपदेशेनुदात्तात् इत्यत्र एकाचविषयः यः उक्तः सः यस्य विभाषा इत्यत्रापि सम्बध्यते इति भावः।
दरिद्र इति धातुः तु एका च नास्ति, अतः यस्य विभाषा इति निषेधः तत्र न प्रवर्तते वा न वा। अतः दरिद्राधातोः क्तप्रत्ययपरतः दरिद्रितः इत्येव तत्र प्रयोगः इति अत्र उच्यमानं वर्तते। अपि च नायम् आदितधातुः भ्रमणीयः, पूर्वं पठितमस्ति अस्माभिः। दरिद्रधातुः आकारान्तः अस्ति, आतोलोपीडचैतन्येन आकारलोपः अत्र भवति इत्यपि स्मरन्तु। अस्तु, अद्यतनपाठे एतावानेव विशेषः अत्र पठ्यते, अत्रैव उपसंह्रियते। अग्रिमं सूत्रमादाय अग्रिमे पाठे उपस्थिताः भविष्यामः। मङ्गलं। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च पूर्वकृदन्तप्रकरणस्यास्य अस्माकं क्रमे एषः 24 पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवेभ्यः।